हरि ओम नष्टेः मन्नो वेदद्रदागदाभोज पुष्यते विश्वामांसिकां दाक्यामदा समागन्तिकाः विजातहस्पृते न दाजा दातहस्पदा मन्येन्द्रोः मन्यदेवास देवो मन्यभूतावरोणो जातवेहेदाः मन्यं ध्यायेन देवानो हीर्यापायिनोः मन्योतपादार्दोषाः वीः मन्योतस्त्रिभिः यां पचाचापचाविजहित्व उन्न उग्रं देवाजोः तन्मारो रुद्रे शिवजमे कृतं एकोः मानचितं विशंसीषादे कृतकृतयाः इमं धर्मगोचम् इदिगाय पुण्यगे ये जगचन्द्रागिमानवप्रभोः भोस्माकमन्यनिपावायः क्रियन्ते नामाकृत्माशे यतः भूत आबोहोत्या सहजापुत्रदायक सह वृत्तारं कृत्वाः मन्यो सामे देहे दे जीवानस्य संकृते कं द्रष्टणं भुजं श्रवागोर्तमस्तभ्यं दत्तापनित्यमन्योः विगिम्बरः दाधराधाधरः अपलायन्दां ओम उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं वच्चो मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरं महाविष्णुं ज्वलन्तं विश्वतोमुखं उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं नरसिंहं वेत्नं भद्रं मृत्यो नमामि उग्रं वीरमहाविष्णुं ज्वलन्तं विश्वतोमुखं మాట్లాడదు
పెట్టిన ప్రతి రోజు